ओ नमो विद्वद्भ्यः सर्वेभ्यः श्रोतृभ्यः। अद्य वादि प्रकरणान्तर्गत च्युतिर आसेचने इति धातुम् आरभ्य रूपाणि उच्यन्ते। चिति संज्ञाने इति धातु पर्यन्तं रूपाणि उक्तानि। च्युतिर इति धातुः आसेचने अर्थे वर्तते। आसेचनं किं भवति? तत्र आह ग्रन्थकारः सेचनम् आर्द्रीकरणम् आङ् ईषदर्थे अभिव्याप्तौ च। सेचनं भवति आर्द्रीकरणम्। जलेन भूम्यादिकम् आर्द्रीक्रियते, सिच्यते। तत्र सेचन शब्दात् प्राक् आङ् इत्युपसर्ग योगो वर्तते। धातुना सह ङित् भवति आङ् इति निपातः। यथोक्तं कारिकायाम् ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोरङित्। इयं कारिका स्मर्यते न वा? एकः अङित् आ अस्ति निपातः, अपरश्च ङित् अस्ति आङ् इति। तस्यापि ङकारस्य इत् संज्ञायां लोपे आ इत्येव अवशिष्यते। तत्र कथम् उभयोः भेदः अस्माभिः ज्ञातुं शक्यते यत् कः आ इति निपातः ङित् वर्तते, कश्च अङित् वर्तते इति। निपात एका जनाङ् इति सूत्रे अनाङ् इति पर्युदाशः कृतः। आङ् भिन्नः एकाज्यः निपातः सः प्रगृह्यसंज्ञो भवति इति उक्तम्। तत्र प्रगृह्यसंज्ञायां ङितः आङ् इत्यस्य पर्युदाशः अस्ति। अर्थात यह अङित् वर्तते आ स तु प्रगृह्यसंज्ञको भवति। प्रगृह्यसंज्ञायां सत्यां तस्य प्रकृतिभावो भवति। आ एवं नु मन्यसे, आ एवं किल तत्। अनयोः वाक्ययोः यः आ वर्तते निपातः सः अङित् अस्ति, आङ् भिन्नः अस्ति। अतः तस्य प्रगृह्यसंज्ञा अस्ति। प्रगृह्यत्वात् प्रकृतिभावो भवति। आ एवं अत्र वृद्धिः सन्धिर् न भवति। कथं ज्ञायते अयम् अङित् आ वर्तते, कुत्र आ ङित् वर्तते इति? ज्ञानार्थं तयोः भेद परिचयार्थं कारिकायाम् उक्तं यः आ इति निपातः ईषत् इत्यर्थे वर्तते, यश्च क्रियायोगे अर्थात क्रियावाचक धातुना युक्तो वर्तते, यः मर्यादायाम् अर्थे वर्तते, यश्च अभिविधौ अर्थे वर्तते, स आ इति निपातः ङित् ज्ञेयः एतम् आतं ङितं विद्यात्। यश्च वाक्ये स्मरणे प्रयुज्यते आ इति निपातः सः अङित् अस्ति। यथा आ एवं नु मन्यसे, आ एवं किल तत् इत्यर्थः। अतएव आ उष्णम् इत्यत्र आङ् ङित् वर्तते निपातः ईषत् अर्थे। आ इत्यस्य अर्थः वर्तते ईषत्, अतः ङित् अस्ति। ङित्वात् तस्य प्रगृह्यसंज्ञा नास्ति, अतः प्रकृतिभावो न भवति। आ उष्णम् इत्यत्र गुणो भवति।
आकारस्य उकारस्य च उभयोः स्थाने ओकारः गुणो भवति ओष्णम् इत्युच्यते। तस्य अर्थः भवति ईषत् उष्णम्। यथा तत्र आङ्गः ईषत् इत्यर्थः तथैव अत्र आसेचनम् इत्यत्र आङ्गः ईषत् इत्यर्थो वर्तते। आसेचनम् इत्यत्र यः आङ् वर्तते क्रियया सह वर्तते, अतः आङ् अस्ति। अयम् आङ् ईषत् अर्थे वर्तते, अतः आसेचनम् इत्यस्य अर्थः ईषत् सेचनम्। अथवा अभिव्याप्तौ वर्तते, अभिविधौ अपि आङ् अस्ति, व्यापकतया सेचनम् आसेचनम् तस्मिन् अर्थे धातुरयं वर्तते। अत्र धातौ इकारस्य रेफस्य च पृथक् पृथक् इति संज्ञा न कर्तव्या। भवितुं तु अर्हति इकारस्य उपदेशे जनुनासिक इत् इति सूत्रेण, रेफस्य हलन्त्यम् इति सूत्रेण पृथक् पृथक् इति संज्ञा भवितुम् अर्हति, किन्तु पृथक् पृथक् इति संज्ञायां सत्याम् इकारस्य इति संज्ञा अस्ति, अतः अयं धातुः इदित् भविष्यति। इदित्वे सति इदितो नुम् धातुः इति सूत्रेण नुमागमापत्तिर्भविष्यति, किन्तु अयं धातुः नुमागम विशिष्टो नास्ति। अतः अत्र इर् इति समुदायस्य इत संज्ञार्थं भगवता वार्तिककृता वार्तिकं विहितं तदस्ति इर इत संज्ञा वाच्या। धातोः अवयवः यः इर् अस्ति तस्य इरः इत संज्ञा वक्तव्या। इर् इत्यस्य इत संज्ञायां तस्य समुदायस्य लोपो भवति, च्युत इति धातुः अवतिष्ठते इत संज्ञा विरहितः। यद्यपि चक्षिं धातौ अपि इकारः नकारश्च एतौ द्वौ वर्णौ इतौ स्तः, तत्र तु समुदायस्य इत संज्ञा विधायकं सूत्रं नास्ति। इकारस्य पृथक् भवति इत संज्ञा उपदेशे जनुनासिक इत्यनेन, नकारस्य च पृथक् एव भवति हलन्त्यम् इत्यनेन। तत्रापि इदितो नुम् धातुः इति सूत्रेण इदित्वात् नुमागमापत्तिः अस्ति, तत्रापि नुम् न इष्टः। तत्र नुमो वारणं क्रियते कथं, केन प्रकारेण नुमागमस्य निवारणं विधीयते। तत्र आचार्यैः व्याख्यातं यत् इदितो नुम् धातुः इति सूत्रे अन्ते इत्यस्य अनुवृत्त्या अन्त्येयः इत् ह्रस्वः इकारः तस्य इत संज्ञा यस्मिन् धातौ स धातुः इदित् शब्देन बोध्यः। अर्थात इदित् इत्यस्य तात्पर्यम् अस्ति अन्तेदित्। अन्तेदित् यः धातुः तस्मात् धातोः नुम् भवति, अथवा तस्य धातोः नुम् भवति। चक्षिङ् इत्यत्र इत् इकारः इत संज्ञकः अस्ति, किन्तु सः अन्त्यो नास्ति, अतः अन्त्येदित्वाभावात् तस्य नुम् न भवति। तथा अत्रापि समाधानं कर्तुं शक्यते। तत्र पुनः किमर्थम् इद इत संज्ञा वाच्या इति वार्तिक कृता वार्तिकं कृतम् इति चेत् आशंका यदि अस्ति तर्हि इरितो वा इति वक्ष्यमाण सूत्रे विशेषणार्थं तत् इति मन्तव्यम्। इर् इत्यस्य समुदायस्य इत संज्ञा यस्य धातोः सः धातुः भवति इरित्। तस्य इरितः धातोः परस्य चिलेः स्थाने सिजादेशं बाधित्वा अङ्गादेशो भवति विकल्पेन।
इदितो वा इति सूत्रेण तत्र विशेषणार्थम इर इति समुदायस्य संज्ञा वार्तिकृता विहिता इति समाधानं ज्ञातव्यम् भवतु नाम अग्रे अस्य धातोः रूपाणि वक्तव्यानि लटि लकारे च्युत इत्यत्र उपधायाम् उकारः इक वर्तते तस्य शपि परे गुणो भविष्यति एवं तासी परे से प्रत्यये परेपि गुणो भविष्यति गुणे कृते लटि रूपाणि भवन्ति च्योतति च्योततः च्योतन्ति च्योतसि च्योतथः च्योतथ च्योतामि च्योतावः च्योतामः लिटि प्रथम पुरुषैक वचने मध्यम पुरुषैक वचने उत्तम पुरुषैक वचने च तिपि सिपि मिपि पित्वात् कित्वा भावे उपधायाः गुणो भवति अन्येषु प्रत्ययेषु असंयोगात् लिटि इति कित्वात् किङिति च इति गुण निषेधो भवति अतः लिटि रूपाणि भवन्ति चुच्योता चुच्युततुः चुच्युतुः चुच्योतिथा चुच्युतथुः चुच्युता चुच्योता चुच्युतिव चुच्युतिमः लुटि तासी उपधा गुणे च्योतिता च्योतितारौ च्योतितारः च्योतितासि च्योतितास्थः च्योतितास्थः च्योतितास्मि च्योतितास्वः च्योतितास्मः एवं लिटि से प्रत्यय परे अपि गुणे च्योतिष्यति च्योतिष्यतः ज्योतिष्यन्ति ज्योतिष्यसि ज्योतिष्यथः ज्योतिष्यथ ज्योतिष्यामि ज्योतिष्यावः ज्योतिष्यामः लोटि च्योततु च्योततात् च्योतताम् च्योतन्तु च्योत च्योततात् च्योततम् च्योतत च्योतानि च्योताव च्योताम लङि अच्योतत् अच्योतताम् अच्योतन् अच्योतः अच्योततम् अच्योतत अच्योतम् अच्योताव अच्योताम विधिलिंगी च्योतेत् च्योतेताम् च्योतेयुः च्योतेः च्योतेतम् च्योतेत च्योतेयम् च्योतेव च्योतेम आशीर्लिंगी यासुडः कित्वात् गुण निषेधो भवति च्युत्यात् च्युत्यास्ताम् च्युत्यासुः च्युत्याः च्युत्यास्तम् च्युत्यास्तः च्युत्याशम् च्युत्याश्व च्युत्याश्मा लुङि चले स्थाने अंगादेशार्थम सूत्रमस्ति इरितो वा पदद्वयम् एव अस्ति अत्र सूत्रे अत्र अनेकेषां पदानाम् अनुवृत्तिः अपेक्ष्यते यतो हि सूत्रस्य अर्थः दीर्घः अस्ति इरितो धातोः इत्यस्य पदस्य अनुवृत्तिरस्ति धातोरेकाचो हलादे क्रियाशमभिहारे यङ् इति सूत्रात् चलेः सिच इति सूत्रात् अन् अस्यति वक्ति ख्यातिभ्यों इति सूत्रात् परस्मै पदे पुषादि द्युत्याद्य लृदितः परस्मै पदेषु इति सूत्रात् परस्मै पदेषु इति पदस्य अनुवृत्तिरस्ति एतेषां पदानाम् अनुवृत्त्या अस्य सूत्रस्य अर्थो भवति इरितो धातोः इतः इति विशेषणं धातोः इत्यस्य इरित इर इत्संज्ञकः यस्य धातोः अवयवः सः धातुः इरित् तस्मात् धातोः विहितः यः च्लिः तस्य च्लेः स्थाने अङ् वा स्यात् सिजादेशं बाधित्वा विकल्पेन अङ् आदेशो भवति परस्मैपदे परे परस्मैपदी धातुरस्ति परस्मैपद संज्ञकाः अतिवादयः प्रत्ययाः परे सन्ति तेषु परेषु च्ले लुङि इति सूत्रेण विहितस्य च्लेः स्थाने च्लेः सिच् इति सूत्रेण प्राप्तं सिजादेशं बाधित्वा धातोः इरित्वात् इरितो वा इति सूत्रेण
अंगादेशो विकल्पेन भवति। अंगि अकारः अवशिष्यते, स च ङित् अस्ति ङित्वात् तस्मिन् परे च्युत धातोः उपधायाः उकारस्य स्थाने पुगन्त लघुपथस्य च इति प्राप्तस्य गुणस्य निषेधो भवति किङिति च इति सूत्रेण। अतः गुणाभावे रूपं भवति लुङि लकारे अच्युतात् अच्युतताम् अच्युतन् अच्युतः अच्युततम् अच्युतत अच्युतम् अच्युताव अच्युतामः। विकल्पेन अस्ति अंगादेशः, अंगादेशाभावे सिजादेशो भवति। सिचः वलाद्यार्थधातुकत्वात् इडागमो भवति। तिपः सिपः इकारस्य इतश्च इति लोपे अप्रिक्तत्वात् तस्य अस्ति सिचो प्रिक्ते इति ईडागमो भवति। इट इति इति सिचः सकारस्य लोपो भवति। ह्रस्वस्य इकारस्य इडः दीर्घस्य ईकारस्य ईटः उभयोः स्थाने सवर्ण दीर्घ एकादेशो भवति। एवं च सिचि परे गुणो भवति चितः उपधायाः उकारस्य। एवं च रूपं जायते अच्योतीत् अच्योतिष्ठाम् अच्योतिषुः अच्योतिः अच्योतिष्ठम् अच्योतिष्ठ अच्योतिषम् अच्योतिष्व अच्योतिष्म। एवं च लुङि रूपद्वयम् लृङि अच्योतिष्यत् अच्योतिष्यताम् अच्योतिष्यन् अच्योतिष्यः अच्योतिष्यतम् अच्योतिष्यत अच्योतिष्यम् अच्योतिष्याव अच्योतिष्याम। अग्रे च्युतिर्क्षरणे इति धातुः वर्तते। क्षरणे अर्थे च्युतिर् अयमपि इरित धातुः अस्ति। इरः इत्संज्ञावाच्या इति वार्तिकेन इर् इत्यस्य इत्संज्ञा भवति। च्युत् इति धातुरूपम् अवशिष्यते। पूर्व धातोः अपेक्षया अत्र आदिः षकारः अधिकः अस्ति। अन्यत् सर्वं धातुरूपं समानम् अस्ति। अतः तद्वदेव अस्यापि रूपाणि भविष्यन्ति। इरित्वात् लुङि लकारे इरितो वा इति सूत्रेण चिलेः स्थाने विकल्पेन अंगादेशो भविष्यति। अतः रूपद्वयं तत्र भविष्यति। अस्य रूपं वक्तव्यं। प्रथमं लटि च्योतति च्योततः च्योतन्ति च्योतषि च्योतथः च्योतथ च्योतामि च्योतावः च्योतामः। लिटि धातोः द्वित्वे शरपूर्वाः खयः इत्यनेन शकाररूप सरपूर्वस्य खयः चकारस्य हलादिः शेषः इति हलादिशेषं बाधित्वा शरपूर्वाः खयः इति सूत्रेण शेषो भवति। अतः अभ्यासे चु इति अवशिष्यते। तेन लिटि रूपाणि भवन्ति चुश्च्योत चुश्च्युततुः चुश्च्युतुः चुश्च्योतिथ चुश्च्युतथुः चुश्च्युत चुश्च्योत चुश्च्युतिव चुश्च्युतिमा। लुटि च्योतिता च्योतितारौ च्योतितारः च्योतितासि च्योतितास्थः च्योतितास्थः च्योतितास्मि च्योतितास्वः च्योतितास्मा। लिटि च्योतिष्यति च्योतिष्यतः च्योतिष्यन्ति च्योतिष्यसि च्योतिष्यथः च्योतिष्यथ च्योतिष्यामि च्योतिष्यावः च्योतिष्यामः। लोटि च्योततु च्योततात् च्योतताम् च्योतन्तु च्योतात च्योततात् च्योततम् च्योतत च्योतानि च्योताव च्योताम। लङि अच्योतत् अच्योतताम्
अस्त्योतन अस्त्योतः अस्त्योततम अस्त्योतत अस्त्योतम अस्त्योताव अस्त्योतम विधिलिंगी स्त्योतेत स्त्योतेताम स्त्योतेयुः स्त्योतेः स्त्योतेतम स्त्योतेत स्त्योतेयम स्त्योतेव स्त्योतेम आशीर्लिंगी स्त्युत्यात् स्त्युत्यास्ताम स्त्युत्याशुः स्त्युत्याः स्त्युत्यास्तम स्त्युत्यास्त स्त्युत्यासम स्त्युत्यासुव स्त्युत्यास्म लुंगी अंग आदेश पक्षे अंगहंगित्वात् गुणाभावे अस्त्युतत् अस्त्युततम अस्त्युतन अस्त्युतः अस्त्युततम अस्त्युतत अस्त्युतम अस्त्युताव अस्त्युतामः अंगो भावे सिचि अस्त्योतीत अस्त्योतिष्ठाम अस्त्योतिषु अस्त्योतिः अस्त्योतिष्ठम अस्त्योतिष्ठ अस्त्योतिषम अस्त्योतिष्व अस्त्योतिष्म लिंगी अस्त्योतिष्यत अस्त्योतिष्यत् अस्त्योतिष्यताम अस्त्योतिष्यन् अस्त्योतिष्यः अस्त्योतिष्यतम अस्त्योतिष्यत अस्त्योतिष्यम् अस्त्योतिष्याव अस्त्योतिष्याम अग्रे ग्रन्थः अस्ति यकार रहितो व्ययम् अयं धातुः यह धातुः उक्तः च्युतिर् तत्र चकारानन्तरं यकारः वर्तते मतभेदेन अत्र यकार विरहितः अपि अर्थात् च्युतिर् इति धातुरपि अस्ति रूपाणि सर्वाणि तथैव यकार विरहितानि भविष्यन्ति समानानि अतः पुनरपि अस्य यकार रहितस्य धातोः सर्वाणि रूपाणि न वक्तव्यानि एकैकं रूपं प्रति लकारम् उच्यते लटि श्चोतति लिटि चुश्चोत लुटि श्चोतिता लिटि श्चोतिष्यति लोटि श्चोततु लंगी अश्चोतत् विधिलिंगी श्चोतेत आशीर्लिंगी श्चुत्यात् लुंगी अंग पक्षे अश्चुतत् अंग भावे अश्चोतीत लिंगी अश्चोतिष्यत् अग्रे धातुरस्ति मंथ बिलोडने मंथ धातु बिलोडने अर्थे वर्तते बिलोडनम नाम किम उच्यते बिलोडनम प्रतिघातः प्रतिघातः मंथदंडम गृहीत्वा दध्यादिकं यत् मथ्यते अथवा समुद्रम समुद्रम समुद्रोपि पथ्यते देवासुरैः तत्र मंथने अर्थे अयं प्रसिद्धः धातुः वर्तते मंथः अर्थः प्रसिद्धः अस्य रूपाणि लटि मंथति कार्य विशेषः नास्ति लटि तिपि शपि सम्मेलने मंथति इति रूपम् मंथति मंथतः मंथन्ति मंथसि मंथथः मंथथा मंथामि मंथावः मंथामः इति लटि रूपाणि लिटि मंथ इत्यस्य द्वित्वे अभ्यासे हलादिशेषे म इति अवशिष्यते अतः रूपं भवति ममन्थ ममन्थतुः ममन्थुः ममन्थिथ ममन्थथुः ममन्थ ममन्थ ममन्थिव ममन्थिमा लुटि मंथिता मंथितारौ मंथितारः मंथितासि मंथितास्थः मंथितास्थ मंथितास्मि मंथितासुवः मंथितास्मः लिटि मंथिष्यति मंथिष्यतः मंथिष्यन्ति मंथिष्यसि मंथिष्यतः मंथिष्यथ
मंथिष्यामि मंथिष्यावः मंथिष्यामः। लोटी मंथतु मंथतात् मंथताम् मंथन्तु। मंथ मंथतात् मंथतम् मंथत। मंथानि मंथाव मंथाम। लङि अमंथत अमंथताम् अमंथन् अमंथः अमंथतम् अमंथत। अमंथम् अमंथाव अमंथाम। विधिलिंगि मंथेत मंथेताम् मंथेयुः। मंथेः मंथेतम् मंथेत। मंथेयम् मंथेव मंथेम। आशीर्लिंगि मंथ धातोः उपधायां यः नकारः वर्तते तस्य नकारस्य किति या सुति परे लोपो भवति। अतः नकारः न श्रूयते। किं रूपं भवति? मध्यात् मध्यास्तां मध्यासु। मध्याः मध्यास्तम् मध्यास्त। मध्यासम् मध्यास्व मध्यास्म। तल्लिखितं वर्तते ग्रन्थे यासुटः किदाशिषि इति कित्वात् अनिदिताम् इति न लोपः। आशीर्लिंगी यासुट वर्तते, सः किदाशिषि इति सूत्रेण कित् वर्तते, तस्मिन् किति परे अनिदिताम् सूत्रं किमस्ति? अनिदिताम् हल उपधाया हिङिति। अनेन सूत्रेण उपधाभूतस्य नकारस्य लोपो भवति। यतो हि धातुरयम् इदित नास्ति, अनिदित अस्ति। ये धातवः इदितः भवन्ति, तेषु धातुषु इदित्वात् यः नुमागमो भवति तस्य नकारस्य लोपो न भवति। अतएव उक्तम् अनिदिताम् इति। इदित भिन्नानाम्। अयं धातुः अनिदित अस्ति, तस्मात् कारणात् अस्य नकारस्य लोपः जातः। अग्रे ये धातवः उच्यमानाः सन्ति ते इदितः सन्ति। इदित्वात् तत्र यः नुम् भवति तस्य नकारस्य लोपो न भविष्यति इति ध्येयम्। आशीर्लिंगी रूपम् उक्तम्। अग्रे लुङि अमन्थित अमन्थिष्टाम् अमन्थिषुः। अमन्थिः अमन्थिष्टम् अमन्थिष्टा। अमन्थिषम् अमन्थिष्व अमन्थिष्म। लृङि अमन्थिष्यत् अमन्थिष्यताम् अमन्थिष्यन् अमन्थिष्यः अमन्थिष्यतम् अमन्थिष्यत। अमन्थिष्यम् अमन्थिष्याव अमन्थिष्याम। एवं मन्थधातोः सर्वाणि रूपाणि उक्तानि। अयं धातुः सुतरां प्रसिद्धो वर्तते। अग्रे धातवः सन्ति कुथि पुथि लुथि मथि। हिंसा संक्लेशनयोः। हिंसायाम् अर्थे संक्लेशने अर्थे च एते सर्वे धातवः सन्ति। एतेषु सर्वेषु अन्त्यस्य इकारस्य इत्संज्ञा वर्तते। अतः इदितः सन्ति। इदित्वात् इदितो नुम् धातोः इति सूत्रेण नुमागमो भवति। नुमागमे कृते धातवो भवन्ति कुन्थ पुन्थ लुन्थ मन्थ इति। एतेषां रूपाणि वक्तव्यानि। प्रथमं कुन्थ इति धातोः। लटि कुन्थति कुन्थतः कुन्थन्ति कुन्थसि कुन्थथः कुन्थथ। कुन्थामि कुन्थावः कुन्थामः। लिटि कुन्थ इत्यस्य द्वित्वे अभ्यासे हलादिशेषे ककारस्य कुहोश्चुः इति चुत्वे चकारस्य अभ्यासे चर्च इति चर्त्वेन पुनः चकारे रूपाणि भवन्ति। चुकुन्थ चुकुन्थतुः चुकुन्थुः चुकुन्थिथ चुकुन्थतुः चुकुन्थथुः चुकुन्था चुकुन्था चुकुन्थिव चुकुन्थिम। लुटि कुन्थिता कुन्थितारौ कुन्थितारः कुन्थितासि कुन्थितास्थः कुन्थितास्थ कुन्थितास्मि कुन्थितास्मः कुन्थितास्मः। लृटि कुन्थिष्यति कुन्थिष्यतः कुन्थिष्यन्ति
कुंथिष्यसि कुंथिष्यथः कुंथिष्यत कुंथिष्यामि कुंथिष्यावः कुंथिष्यामः लोटी कुंथतु कुंथतात् कुंथतां कुंथन्तु कुंथ कुंथतात् कुंथतं कुंथत कुंथानि कुंथाव कुंथाम लङि अकुंथत अकुंथताम् अकुंथन् अकुंथः अकुंथतम् अकुंथत अकुंथम अकुंथाव अकुंथाम विधिलिंगि कुंथेत कुंथेताम कुंथेयुः कुंथे कुंथेतम कुंथेत कुंथेयम कुंथेव कुंथेम आशीर्लिंगि अत्र इदित्वात् नकारस्य उपधाभूतस्य लोपो न भवति अनिदिताम् इति परिउदाशात् अतः आशीर्लिंगी रूपाणि सन्ति कुंथ्यात् कुंथ्यास्ताम् कुंथ्यासु कुंथ्याः कुंथ्यास्तम् कुंथ्यास्त कुंथ्यासम् कुंथ्यास्व कुंथ्यास्म ग्रंथे उक्तम इदित्वात् न लोपो न कुंथ्यात् लुङि अकुंथित अकुंथिष्टाम अकुंथिषुः अकुंथीः अकुंथिष्टम अकुंथिष्ट अकुंथिषम अकुंथिष्व अकुंथिष्म लिङि अकुंथिष्यात् अकुंथिष्यताम् अकुंथिष्यन् अकुंथिष्यः अकुंथिष्यतम् अकुंथिष्यत अकुंथिष्यम् अकुंथिष्याव अकुंथिष्याम एवमेव पुथि धातोः नुमिकृते पुंथ इत्यस्य रूपाणि वक्तव्यानि लटि पुंथति पुंथतः पुंथन्ति पुंथसि पुंथथः पुंथथ पुंथामि पुंथावः पुंथामः लिटि पुपुंथ पुपुंथतुः पुपुंथुः पुपुंथिथ पुपुंथथुः पुपुंथ पुपुंथ पुपुंथिव पुपुंथिम लुटि पुंथिता पुंथितारौ पुंथितारः पुंथितासि पुंथितास्थः पुंथितास्थ पुंथितास्मि पुंथितास्वः पुंथितास्मः लिटि पुंथिष्यति पुंथिष्यतः पुंथिष्यन्ति पुंथिष्यसि पुंथिष्यथः पुंथिष्यथ पुंथिष्यामि पुंथिष्यावः पुंथिष्यामः लोटि पुंथतु पुंथतात् पुंथताम् पुंथन्तु पुंथ पुंथतात् पुंथतम् पुंथ पुंथत पुंथानि पुंथाव पुंथाम लङि अपुंथत अपुंथताम् अपुंथन् अपुंथः अपुंथतम् अपुंथत अपुंथम् अपुंथाव अपुंथाम विधिलिङि पुंथेत पुंथेताम् पुंथेयुः पुंथेः पुंथेतम् पुंथेत पुंथेयम् पुंथेव पुंथेम आशीर्लिङि पुंथ्यात् पुंथ्यास्ताम् पुंथ्यासुः पुंथ्याः पुंथ्यास्तम् पुंथ्यास्त पुंथ्यासम् पुंथ्यास्व पुंथ्यास्म लुङि अपुंथीत अपुंथिष्टाम् अपुंथिषुः अपुंथीः अपुंथिष्टम् अपुंथिष्ट अपुंथिषम् अपुंथिष्व अपुंथिष्म लिङि अपुंथिष्यत् अपुंथिष्यताम् अपुंथिष्यन् अपुंथिष्यः अपुंथिष्यतम् अपुंथिष्यत अपुंथिष्यम् अपुंथिष्याव अपुंथिष्याम तथैव लुंथ धातोः लटि लुंथति लुंथतः लुंथन्ति लुंथसि लुंथथः लुंथथ लुंथामि लुंथावः लुंथामः लिटि लुलुंथ लुलुंथतुः लुलुंथुः लुलुंथिथ लुलुंथथुः लुलुंथ लुलुंथ लुलुंथिव लुलुंथिम लुटि लुंथिता लुंथितारौ लुंथितारः लुंथितासि लुंथितास्थः लुंथितास्थ लुंथितास्मि लुंथितास्वः लुंथितास्मः लिटि लुंथिष्यति लुंथिष्यतः लुंथिष्यन्ति लुंथिष्यसि लुंथिष्यतः लुंथिष्यथ लुंथिष्यामि लुंथिष्यावः
लुंठिष्यामः। लोटि लुंठतु लुंठतात् लुंठताम् लुंठन्तु लुंठ लुंठतात् लुंठतम् लुंठत लुंठानि लुंठाव लुंठाम। लङि अलुंठत् अलुंठताम् अलुंठन् अलुंठः अलुंठतम् अलुंठत अलुंठम् अलुंठाव अलुंठाम। विधिलिङि लुंठेत् लुंठेताम् लुंठेयु लुंठेः लुंठेतम् लुंठेत लुंठेयम् लुंठेव लुंठेम। आशीर्लिङि लुंठ्यात् लुंठ्यास्ताम् लुंठ्यासुः लुंठ्याः लुंठ्यास्तम् लुंठ्यास्त लुंठ्यासम् लुंठ्यास्व लुंठ्यास्म। लुङि अलुंठित अलुंठिष्टाम् अलुंठिषुः अलुंठिः अलुंठिष्टम् अलुंठिष्ट अलुंठिषम् अलुंठिष्व अलुंठिष्म। लृङि अलुंठिष्यात् अलुंठिष्यताम् अलुंठिष्यन् अलुंठिष्यः अलुंठिष्यतम् अलुंठिष्यत अलुंठिष्यम् अलुंठिष्याव अलुंठिष्याम। अग्रे मति धातुः अस्ति इदित्वात् नुमागमे मन्थ इति भवति। अस्य आशीर्लिङ् लकारं विहाय अन्येषु सर्वेषु लकारेषु तान्येव रूपाणि भवन्ति, यानि मन्थ विलोटने इत्यस्य केवलम् आशीर्लिङ्गि भेदः वर्तते। तस्य मन्थ विलोटने इत्यस्य उपधानकार लोपो भवति, अस्य इदित्वात् न लोपो न भवति। वदन्तु रूपाणि लटि मंथति मंथतः मंथन्ति मंथसि मंथतः मंथत मंथामि मंथावः मंथामः। लिटि ममन्थ ममन्थतुः ममन्थुः ममन्थिथ ममन्थतुः ममन्त ममन्थ ममन्थिव ममन्थिम। लुटि मंथिता मंथितारौ मंथितारः मंथितासि मंथितास्थः मंथितास्थ मंथितास्मि मंथितास्वः मंथितास्मः। लिटि मंथिष्यति मंथिष्यतः मंथिष्यन्ति मंथिष्यसि मंथिष्यतः मंथिष्यत मंथिष्यामि मंथिष्यावः मंथिष्यामः। लोटि मंथतु मंथतात् मंथताम् मंथन्तु मंथ मंथतात् मंथतम् मंथत मंथानि मंथाव मंथाम। लङि अमन्थत् अमन्थताम् अमन्थन् अमन्थः अमन्थतम् अमन्थत अमन्थम् अमन्थाव अमन्थाम। विधिलिङि मन्थेत् मन्थेताम् मन्थेयुः मन्थेः मन्थेतम् मन्थेत मन्थेयम् मन्थेव मन्थेव मन्थेम। आशीर्लिङि मन्थ्यात् मन्थ्यास्ताम् मन्थ्यासुः मन्थ्याः मन्थ्यास्तम् मन्थ्यास्त मन्थ्यासम् मन्थ्यास्व मन्थ्यास्म। लुङि अमन्थित् अमन्थिष्टाम् अमन्थिषुः अमन्थिः अमन्थिष्टम् अमन्थिष्ट अमन्थिषम् अमन्थिष्व अमन्थिष्म। लिङि अमन्थिष्यात् अमन्थिष्यताम् अमन्थिष्यन् अमन्थिष्यः अमन्थिष्यतम् अमन्थिष्यत अमन्थिष्यम् अमन्थिष्याव अमन्थिष्याम। एवं च एतेषां धातूनां रूपाणि उक्तानि। मन्ये अत्र पाठविरामो विधेयः। अग्रे शीघ्रगत्याम् इति धातुम् आरभ्य ग्रन्थः व्याख्यातव्यः। ओम शांति शांति शांति।